नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषु शिवतमा शिवं बभूवते धनुः शिवाशरव्या यातवतया नो रुद्रमृडय याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाचन्तमया गिरिशन्ताभिजाकसीः यामिषुं गिरिशन्तहस्ते विभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु मायिंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगत यक्ष्मकं सुमना असौ अध्य ओचदधि वक्ता प्रथमो दैव्योऽभिषक् अहीगुश्च सर्वाञ्जङ्भजन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुत्सु मङ्गलः ये चेमां रुद्रा अभितो दिक्षो श्रुताः सहस्रशो वैशाहेड ईमहे असौ यो सर्पतिनीरग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्मुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करं नमः प्रमुञ्च धन्वनस्त्वमुभयो रात्रयोर्ज्यां यास्य ते हस्त इषवः पराता भगवो वप अवतत्य धनुस्त्वगुं सहस्राक्षशतेषु ते विशीर्य शिल्यानां मुखा शिवो नः सुमना भव विज्यं धनुः कवर्दिनो विशल्यो बाणवाङ्मुता अनेशन्नस्येषव आभुरस्य निषङ्गतिः या ते हेतिर्मीढुस्तमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणत्तु विश्वतः अधोय इषुभिस्तवारे अस्मन्निषेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिषीमते पधीरां पतये नमो नमो बभ्रुशाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूतायाहं च यवनानां पतये नमो नमः रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नभीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिनाव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्योजिगां सद्योमुष्णतां पतये नमो नमो असिमच्छोनक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमध्योधन्वाविभ्यश्च ओ नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च ओ नमो नम आयच्छध्यो विसृजध्यश्च ओ नमो नमोऽस्यध्यो विध्यध्यश्च ओ नमो नमः
नासीनेभ्यस्यानेभ्यस्यो नमो नमः स्वपद्यो जाग्रद्यस्यो नमो नमः तिष्ठद्योदावद्यस्यो नमो नमः सभाभ्यस्सभापतिभ्यस्यो नमो नमो अश्वेभ्योऽश्वपतिभ्यस्यो नमः नम आव्याधिनीभ्यो विविध्यङ्गीभ्यश्चो नमो नम उगणाभ्यस्त्रगंहतीभ्यश्चो नमो नमो वृत्सेभ्य वृत्सपतिभ्यश्चो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्चो नमो नमो गणेभ्यो गणपतिभ्यश्चो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चो नमो नमो महद्य शुल्लकेभ्यश्चो नमो नमो रथिभ्यो रथेभ्यश्चो नमो नमो रथेभ्यः रथपतिभ्यश्चो नमो नमः सेनाभ्यश्चेनानिभ्यश्चो नमो नमः शत्रुभ्यः सङ्गृहीतृभ्यश्चो नमो नमः सक्षभ्यो रथकारेभ्यश्चो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्चो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्चो नमो नमो मृगयुभ्यश्वनिभ्यश्चो नमो नमस्वभ्यश्वपतिभ्यश्चो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च चितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो यदिशाय च शिपिविष्काय च नमो मेढुस्तमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्वने च नमो अग्र्याय च प्रथमाय च नम आजपे चाचिराय च नम शीघ्र्याय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नम स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नमश्चूराय चावभिन्दते च नमो वर्मिणे च वरूधिने च नमो भीमिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो धृष्णवे च प्रमृजाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमः तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः कृत्याय च पद्याय च नमः काट्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशङ्क्याय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेध्याय च विद्युत्याय च नम ईध्र्याय च तप्त्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमश्शम्भवे च मयोभवे च नमश्शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः शिवाय च शिवतराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नम आतार्याय चालाद्याय च नमश्चष्ट्याय च फेन्याय च नमश्चिकत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः किंशिलाय च क्षयणाय च नमः कवर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्भ्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हरदय्याय च निवेश्याय च नमः पांसव्याय च रजस्याय च नमः शुष्याय च हरिष्याय च नमो लोप्याय चोलप्याय च नम ऊर्म्याय च सूर्म्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमोपगुरमाणाय च विघ्नते च नम आख्यतते च प्रख्यतते च नमो वस्किरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसत्पते दरिद्रं नीललोहितम्
एषां पुरुषाणां एषां पशूनां मा भेर्मा रोमो एषां किञ्चन ममत या ते रुद्रशिवातनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमां रुद्राय तपसेकपर्तिनी क्षयद्वीराय प्रभरामहेमतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो वयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्जयोश्च मनुरायजे पिता तदस्यामतवरुद्र प्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधीष्पितरं मोत मातरं प्रियामानस्तनोरुद्ररीरिषः मानस्तोके तनये मान आयुषिमानो गोषुमानो अस्मेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुन्नमस्मेदे अस्तु रक्षा च नो अथि च देव ब्रूह्यथा च न शर्म यक्षद्विवर्हाः तो हि श्रुतं गर्तसदं युवानं मृगन्न भीममुपहर्तृमुग्रं रुडाचरित्रे रुद्रस्तवानो अन्यङ्के अस्मन्निव पङ्क्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरखायोः अवस्थिरा मघवध्यस्तनुष्वमीढ्वस्तोकाय तनयाय मृडय मीढुष्टमशिवतमशिवोनः सुमनाभव परमे रुक्ष आयुधं निधाय कृत्यं वसान आचरपि नाकं बिभ्रदागहि विगिरत विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोऽन्यमस्मन्निव पङ्क्तुताः सहस्राणि सहस्रसा बाहोस्तव हेतयः कासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषां सहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवास्यति कङ्खाश्चर्वासः क्षमाचराः नीलग्रीवास्यति कङ्खादिवं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाथः कवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु पिपतो जनान ये पथाङ्पथिरक्षय ऐलवृथाय व्युधः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एतावन्तस्य भूयांसस्य दिशो रुद्रावितस्थिरे येषां सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिव्येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोरीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं विष्णो यश्च नो द्वेष्टितं भोजङ्घे दधामि ॐ त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अक्षुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु ॐ शान्तिश्शान्तिश्शान्तिः ॐ अग्ना विष्णो सजोषसेमा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे पुश्च मे चित्तञ्च महाधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च महोजश्च मे सहश्च मे आयुश्च मे जरा च महात्मा च मे तनोश्च मे शर्म च मे वर्म च मे अङ्गानि च मे हस्तानि च मे परोपुंसि च मे शरीराणि च मे ज्येष्ठ्यञ्च आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे अङ्घश्च मे हेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राकुया च मे वृत्रञ्च मे वृद्धिश्च मे सत्त्वञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वशश्च मे तुषिश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुभदञ्च वृद्धञ्च मरुद्धिश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मसुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे अनुकामश्च मे कामश्च मे
सौ मनसच्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविच्य मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे नीरं च मे लयश्च मे ऋतं च मे अमृतं च मे अयक्ष्मं च मे अनामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमत्रं च मे अभयं च मे सुगं च मे शयनं च मे सूषा च मे सुदिनं च मे ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे मधुश्च मे सद्भिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च औद्भज्यं च मे रयिश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुश्च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे अन्नं च मे अक्षुच्च मे व्रीहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे अणवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्म्या च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे चिकताश्च मे वनस्पतय अस्म्या च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे चिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे अयं च मे शीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च आपश्च मे विरुधश्च औषधयश्च मे पृष्ठपत्यं च मे अकृष्टपत्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च येमश्च इतिश्च मे गतिश्च मे अग्निश्च इन्द्रश्च मे सोमश्च इन्द्रश्च मे सविता च इन्द्रश्च मे सरस्वती च इन्द्रश्च मे पूषा च इन्द्रश्च मे बृहस्पतिश्च इन्द्रश्च मे मित्रश्च इन्द्रश्च मे वरुणश्च इन्द्रश्च मे त्वष्टा च इन्द्रश्च मे ध्याता च इन्द्रश्च मे विष्णुश्च इन्द्रश्च मे अश्विनौ च इन्द्रश्च मे मरुतश्च इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च इन्द्रश्च मे अन्तरिक्षं च इन्द्रश्च मे यजौश्च इन्द्रश्च मे दिशश्च इन्द्रश्च मे मूर्धा च इन्द्रश्च मे प्रजापतिश्च इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च उपांसुश्च मे अन्तर्यामश्च मे ऐन्द्रवायवश्च मे मैत्रावरुणश्च आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मङ्गी च आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे इति ग्राह्याश्च मे इति ग्राह्याश्च ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे महेन्द्रश्च आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्रीवतश्च मे हारियोजनश्च मे विद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णुयाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृत्य आधवनीयश्च आग्नेत्रं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे अववृथश्च मे स्वगाकारश्च मे अग्निश्च कर्मश्च मे अर्कश्च सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे अदितिश्च मे दितिश्च मज्जौश्च मे शक्वरीरङ्गुळयो दिशश्च मे यज्ञेन कल्पन्ताम् ऋक्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे अहोरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्र्यविश्च मे त्र्यवी च मे दित्यवाच्य मे दित्यौही च मे पञ्चवाच्य मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्य मे तुर्यौही च मे पष्टवाच्य मे पष्टौही च उक्षा च मे वश च ऋषभश्च मे हेवेहश्च मे अनड्वाच्च मे धेनुश्च आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामपोनो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां।
एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चाभिजश्च क्रतुश्च सुवश्च मूर्धा च व्यस्नियश्चाञ्चायनश्चाञ्चश्च भौवनश्च भुवनश्चाधिपतिश्च ॐ शान्तिः शान्तिः शान्तिः।